ప్రభావపద్ధతిః. శ్రీమాన్ వెంకటనాచార్యః కవితార్కికకేసరీ వేదాంతాచార్యవర్యో మే సన్నిధత్తాం సదా హృది. శరణాగత సార్థవాహశీలాం శ్రుతిసీమంతపదప్రసాధనార్హాం అధిరంగముపాస్మహే మురారేః మహనీయాం తపనీయపాదుకే త్వాం. శరణాగత సార్థవాహశీలాం శ్రుతిసీమంతపదప్రసాధనార్హాం అధిరంగముపాస్మహే మురారేః మహనీయాం తపనీయపాదుకే త్వాం. శరణాగత సార్థవాహశీలాం శ్రుతిసీమంతపదప్రసాధనార్హాం అధిరంగముపాస్మహే మురారేః మహనీయాం తపనీయపాదుకే త్వాం. ఇహ ఏ భవతీం భజంతి భక్త్యా కృతినః కేశవపాదుకే నియుక్తాః కథయాంబతిరోహితం తృతీయం నయనం త్రీణి ముఖాని వా కిమేషాం. ఇహ ఏ భవతీం భజంతి భక్త్యా కృతినః కేశవపాదుకే నియుక్తాః కథయాంబతిరోహితం తృతీయం నయనం త్రీణి ముఖాని వా కిమేషాం. ఇహ ఏ భవతీం భజంతి భక్త్యా కృతినః కేశవపాదుకే నియుక్తాః కథయాంబతిరోహితం తృతీయం నయనం త్రీణి ముఖాని వా కిమేషాం. మధువైరిపరిగ్రహేషు నిత్యం క్షమయా త్వం మణిపాదుకే సమేత తదపి క్షమసే న కిం పరేషాం త్రిదశాదీశ్వరశేఖరే నివేశం. మధువైరిపరిగ్రహేషు నిత్యం క్షమయా త్వం మణిపాదుకే సమేత తదపి క్షమసే న కిం పరేషాం త్రిదశాదీశ్వరశేఖరే నివేశం. మధువైరిపరిగ్రహేషు నిత్యం క్షమయా త్వం మణిపాదుకే సమేత తదపి క్షమసే న కిం పరేషాం త్రిదశాదీశ్వరశేఖరే నివేశం. ద్వితయం ప్రతియంతి రంగభర్తుః కతిచిత్ కాంచన పాదుకే శరణ్యం అభయాన్వితమగ్రిమం కరం వా భవతి శేఖరితం పదాంబుజం వా. ద్వితయం ప్రతియంతి రంగభర్తుః కతిచిత్ కాంచన పాదుకే శరణ్యం అభయాన్వితమగ్రిమం కరం వా భవతి శేఖరితం పదాంబుజం వా. ద్వితయం ప్రతియంతి రంగభర్తుః కతిచిత్ కాంచన పాదుకే శరణ్యం అభయాన్వితమగ్రిమం కరం వా భవతి శేఖరితం పదాంబుజం వా. భరతాశ్వసనేషు పాదశబ్దం వసుధాశ్రోత్రసముద్భవో మునీంద్రః పఠతి త్వయి పాదుకే తతస్త్వం నియతం రామపదాదభిన్నభూమా. భరతాశ్వసనేషు పాదశబ్దం వసుధాశ్రోత్రసముద్భవో మునీంద్రః పఠతి త్వయి పాదుకే తతస్త్వం నియతం రామపదాదభిన్నభూమా. భరతాశ్వసనేషు పాదశబ్దం వసుధాశ్రోత్రసముద్భవో మునీంద్రః పఠతి త్వయి పాదుకే తతస్త్వం నియతం రామపదాదభిన్నభూమా. మకుటేషు నివిశ్య దిక్పతీనాం పదమేవ ప్రతిపద్య దైత్యహంతుః పరిరక్షసి పాదుకే పదం త్వం క్వను భిద్యేత గరీయసాం ప్రభావః. మకుటేషు నివిశ్య దిక్పతీనాం పదమేవ ప్రతిపద్య దైత్యహంతుః పరిరక్షసి పాదుకే పదం త్వం క్వను భిద్యేత గరీయసాం ప్రభావః. మకుటేషు నివిశ్య దిక్పతీనాం పదమేవ ప్రతిపద్య దైత్యహంతుః పరిరక్షసి పాదుకే పదం త్వం క్వను భిద్యేత గరీయసాం ప్రభావః. జగతామభిరక్షణే త్రయాణాం
अधिकारम् मणिपादुके वहन्त्योः युवयोः परिकर्मकोटिलग्नम् चरणद्वन्द्वमवैमिरङ्गभर्तुः जगतामभिरक्षणे त्रयाणाम् अधिकारम् मणिपादुके वहन्त्योः युवयोः परिकर्मकोटिलग्नम् चरणद्वन्द्वमवैमिरङ्गभर्तुः जगतामभिरक्षणे त्रयाणाम् अधिकारम् मणिपादुके वहन्त्योः युवयोः परिकर्मकोटिलग्नम् चरणद्वन्द्वमवैमिरङ्गभर्तुः पदरक्षिणि वत्सलानि कामम् रघुवीरस्य पदाम्बुजादपि त्वम् यतसौ भरतस्त्वयांशवत्वात् न पुनस्तादृशमन्वभूद्वियोगम् पदरक्षिणि वत्सलानि कामम् रघुवीरस्य पदाम्बुजादपि त्वम् यतसौ भरतस्त्वयांशवत्वात् न पुनस्तादृशमन्वभूद्वियोगम् पदरक्षिणि वत्सलानि कामम् रघुवीरस्य पदाम्बुजादपि त्वम् यतसौ भरतस्त्वयांशवत्वात् न पुनस्तादृशमन्वभूद्वियोगम् अभिगम्य मुकुन्दपादुके त्वाम् अपनीता तपवारणैः शिरोभिः हरिताम् पतयो दुरापमन्यैः अनघच्छायमवाप्नुवन्ति भोगम् अभिगम्य मुकुन्दपादुके त्वाम् अपनीता तपवारणैः शिरोभिः हरिताम् पतयो दुरापमन्यैः अनघच्छायमवाप्नुवन्ति भोगम् अभिगम्य मुकुन्दपादुके त्वाम् अपनीता तपवारणैः शिरोभिः हरिताम् पतयो दुरापमन्यैः अनघच्छायमवाप्नुवन्ति भोगम् अपहायसितासितानुपायान् अरविन्दे क्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत्तिम् त्वदसाधारणभोगसाभिलाषाः अपहायसितासितानुपायान् अरविन्दे क्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत्तिम् त्वदसाधारणभोगसाभिलाषाः अपहायसितासितानुपायान् अरविन्दे क्षणपादुके महान्तः त्वदनन्यतया भजन्ति वृत्तिम् त्वदसाधारणभोगसाभिलाषाः प्रणमन्ति नवाविधैर्विपाकात् य इमे रङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् प्रणमन्ति नवाविधैर्विपाकात् य इमे रङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् प्रणमन्ति नवाविधैर्विपाकात् य इमे रङ्गनरेन्द्रपादुके त्वाम् उपजातमनुत्तमाङ्गमेषाम् उभयेषामपि चित्रमुत्तमाङ्गम् तव केशवपादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवम् प्रतीमः तव केशवपादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवम् प्रतीमः तव केशवपादुके प्रभावः मम दुष्कर्म च नन्वनन्तसारे नियमेन तथापि पश्चिमस्य प्रथमेनैव पराभवम् प्रतीमः अस्त्रभूषणतयैव केवलम् विश्वमेतदखिलम् विभक्ति यः अक्लमेन मणिपादुके त्वया
सोऽपि शेखरतयैव धार्यते अत्र भूषणतयैव केवलम् विश्वमेतदखिलम् विभक्ति यः अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते अत्र भूषणतयैव केवलम् विश्वमेतदखिलम् विभक्ति यः अक्लमेन मणिपादुके त्वया सोऽपि शेखरतयैव धार्यते रामपादसहधर्मचारिणीम् पादुके निखिलपातकच्छिदम् त्वामशेषजगतामधीश्वरीम् भावयामि भरताधिदेवताम् रामपादसहधर्मचारिणीम् पादुके निखिलपातकच्छिदम् त्वामशेषजगतामधीश्वरीम् भावयामि भरताधिदेवताम् रामपादसहधर्मचारिणीम् पादुके निखिलपातकच्छिदम् त्वामशेषजगतामधीश्वरीम् भावयामि भरताधिदेवताम् चूडाकपालव्यतिशङ्गदोषम् विमोचयिष्यन्निव विष्णुपत्याः कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वा चूडाकपालव्यतिशङ्गदोषम् विमोचयिष्यन्निव विष्णुपत्याः कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वा चूडाकपालव्यतिशङ्गदोषम् विमोचयिष्यन्निव विष्णुपत्याः कृतादरः केशवपादरक्षे बिभर्ति बालेन्दुविभूषणस्त्वा त्वयैव नित्यम् मणिपादरक्षे राजन्वती सृष्टिरियम् प्रजानाम् स्त्रीराज्यदोषप्रशमाय नूनम् निर्दिश्यसे नाथ विशेषणेन त्वयैव नित्यम् मणिपादरक्षे राजन्वती सृष्टिरियम् प्रजानाम् स्त्रीराज्यदोषप्रशमाय नूनम् निर्दिश्यसे नाथ विशेषणेन त्वयैव नित्यम् मणिपादरक्षे राजन्वती सृष्टिरियम् प्रजानाम् स्त्रीराज्यदोषप्रशमाय नूनम् निर्दिश्यसे नाथ विशेषणेन बिभर्षि नित्यम् मणिपादुके त्वम् विश्वम्भरम् धाम निजेन भूम्ना तवानुभावश्चुलकीकृतोऽयम् भक्तैरजस्रम् भवतीम् दधानैः बिभर्षि नित्यम् मणिपादुके त्वम् विश्वम्भरम् धाम निजेन भूम्ना तवानुभावश्चुलकीकृतोऽयम् भक्तैरजस्रम् भवतीम् दधानैः बिभर्षि नित्यम् मणिपादुके त्वम् विश्वम्भरम् धाम निजेन भूम्ना तवानुभावश्चुलकीकृतोऽयम् भक्तैरजस्रम् भवतीम् दधानैः परस्य पुंसः पदसन्निकर्षे तुल्याधिकाराम् मणिपादुके त्वाम् उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषासमम् शेषगरुत्मदाद्याः परस्य पुंसः पदसन्निकर्षे तुल्याधिकाराम् मणिपादुके त्वाम् उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषासमम् शेषगरुत्मदाद्याः परस्य पुंसः पदसन्निकर्षे तुल्याधिकाराम् मणिपादुके त्वाम् उत्तंसयन्ति स्वयमुत्तमाङ्गैः शेषासमम् शेषगरुत्मदाद्याः मुकुन्दपादाम्बुजधारिणि त्वाम् मोहादनुत्तंसयताम् जनानाम् मूर्ध्नि स्थिता दुर्लिपयो भवन्ति प्रशस्तवर्णावलयस्तदीयाः मुकुन्दपादाम्बुजधारिणि त्वाम् मोहादनुत्तंसयताम् जनानाम्
मूर्ध्नि स्थिता दुर्लिपयो भवन्ति प्रशस्तवर्णावलयस्तदीयाः मुकुन्दपादाम्बुजधारिणि त्वाम् मोहादनुत्तंसयताम् जनानाम् मूर्ध्नि स्थिता दुर्लिपयो भवन्ति प्रशस्तवर्णावलयस्तदीयाः भूमिश्रुतीनाम् भुवनस्य धात्री गुणैरनन्ता विपुला विभूत्या स्थिरा स्वयम् पालयितुम् क्षमानः सर्वम् सहा शौरिपदावनि त्वम् भूमिश्रुतीनाम् भुवनस्य धात्री गुणैरनन्ता विपुला विभूत्या स्थिरा स्वयम् पालयितुम् क्षमानः सर्वम् सहा शौरिपदावनि त्वम् भूमिश्रुतीनाम् भुवनस्य धात्री गुणैरनन्ता विपुला विभूत्या स्थिरा स्वयम् पालयितुम् क्षमानः सर्वम् सहा शौरिपदावनि त्वम् धैर्यम् कुलक्षोणिभृताम् विधत्से शेषादयस्त्वाम् शिरसा वहन्ति पदप्रसूता परमस्य पुंसः पृथ्वी महिम्ना मणिपादुके त्वम् धैर्यम् कुलक्षोणिभृताम् विधत्से शेषादयस्त्वाम् शिरसा वहन्ति पदप्रसूता परमस्य पुंसः पृथ्वी महिम्ना मणिपादुके त्वम् धैर्यम् कुलक्षोणिभृताम् विधत्से शेषादयस्त्वाम् शिरसा वहन्ति पदप्रसूता परमस्य पुंसः पृथ्वी महिम्ना मणिपादुके त्वम् दैत्याधिपानाम् बलिनाम् किरीटा निक्षेपनम् ते यदि नाभ्यनन्दन् रङ्गेशपादावनिरङ्गधाम्नः सोपानताम् प्राप्य वहन्त्यमीत्वाम् दैत्याधिपानाम् बलिनाम् किरीटा निक्षेपनम् ते यदि नाभ्यनन्दन् रङ्गेशपादावनिरङ्गधाम्नः सोपानताम् प्राप्य वहन्त्यमीत्वाम् दैत्याधिपानाम् बलिनाम् किरीटा निक्षेपनम् ते यदि नाभ्यनन्दन् रङ्गेशपादावनिरङ्गधाम्नः सोपानताम् प्राप्य वहन्त्यमीत्वाम् शेषो गरुत्मान्मणिपादपीठी त्वम् चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यम् शिरसा वहन्ति शेषो गरुत्मान्मणिपादपीठी त्वम् चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यम् शिरसा वहन्ति शेषो गरुत्मान्मणिपादपीठी त्वम् चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यम् शिरसा वहन्ति परस्य पुंसः परमम् पदम् तत् बिभर्षि नित्यम् मणिपादुके त्वम् अन्यादृशाम् व्योमसदाम् पदानि त्वय्यायतन्ते यदिदम् न चित्रम् परस्य पुंसः परमम् पदम् तत् बिभर्षि नित्यम् मणिपादुके त्वम् अन्यादृशाम् व्योमसदाम् पदानि त्वय्यायतन्ते यदिदम् न चित्रम् परस्य पुंसः परमम् पदम् तत् बिभर्षि नित्यम् मणिपादुके त्वम् अन्यादृशाम् व्योमसदाम् पदानि त्वय्यायतन्ते यदिदम् न चित्रम् पादौ मुरारे शरणम् प्रजानाम् तयोस्तदेवासि पदावनि त्वम् शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका पादौ मुरारे शरणम् प्रजानाम्
तयोस्तदेवासि पदावनित्वम् शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका पादौ मुरारे शरणम् प्रजानाम् तयोस्तदेवासि पदावनित्वम् शरण्यतायास्त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका अन्येषु पद्माकमलासनाद्यैः अङ्गेषु रङ्गाधिपते श्रितेषु पदावनित्वामधिगम्य जातम् पदम् मुरारेरधिदैवतम् नः अन्येषु पद्माकमलासनाद्यैः अङ्गेषु रङ्गाधिपते श्रितेषु पदावनित्वामधिगम्य जातम् पदम् मुरारेरधिदैवतम् नः अन्येषु पद्माकमलासनाद्यैः अङ्गेषु रङ्गाधिपते श्रितेषु पदावनित्वामधिगम्य जातम् पदम् मुरारेरधिदैवतम् नः क्षणम् सरोजे क्षणपादुके यः कृतादरः किम् कुरुते भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रम् भ्रूकिङ्करास्तस्य पुरन्दराद्याः क्षणम् सरोजे क्षणपादुके यः कृतादरः किम् कुरुते भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रम् भ्रूकिङ्करास्तस्य पुरन्दराद्याः क्षणम् सरोजे क्षणपादुके यः कृतादरः किम् कुरुते भवत्याः अकिञ्चनस्यापि भवन्ति शीघ्रम् भ्रूकिङ्करास्तस्य पुरन्दराद्याः वहन्ति ये माधवपादुके त्वाम् ऊह्यन्त एते दिवि निर्विघाताः हंसेन नित्यम् शरदभ्रभासा कैलासगौरेण ककुत्मता वा वहन्ति ये माधवपादुके त्वाम् ऊह्यन्त एते दिवि निर्विघाताः हंसेन नित्यम् शरदभ्रभासा कैलासगौरेण ककुत्मता वा वहन्ति ये माधवपादुके त्वाम् ऊह्यन्त एते दिवि निर्विघाताः हंसेन नित्यम् शरदभ्रभासा कैलासगौरेण ककुत्मता वा रुद्रम् श्रितो देवगणः स रुद्रः पद्मासनम् सोऽपि च पद्मनाभम् सत्त्वामनन्तो न पुनस्त्वमन्यम् क एष पादावनिते प्रभावः रुद्रम् श्रितो देवगणः स रुद्रः पद्मासनम् सोऽपि च पद्मनाभम् सत्त्वामनन्तो न पुनस्त्वमन्यम् क एष पादावनिते प्रभावः रुद्रम् श्रितो देवगणः स रुद्रः पद्मासनम् सोऽपि च पद्मनाभम् सत्त्वामनन्तो न पुनस्त्वमन्यम् क एष पादावनिते प्रभावः परस्य धाम्नः प्रतिपादनार्हाम् वदन्ति विद्याम् मणिपादुके त्वाम् यतस्तवैवाधिगमे प्रजानाम् दूरी भवत्युत्तरपूर्वमंहः परस्य धाम्नः प्रतिपादनार्हाम् वदन्ति विद्याम् मणिपादुके त्वाम् यतस्तवैवाधिगमे प्रजानाम् दूरी भवत्युत्तरपूर्वमंहः परस्य धाम्नः प्रतिपादनार्हाम् वदन्ति विद्याम् मणिपादुके त्वाम् यतस्तवैवाधिगमे प्रजानाम् दूरी भवत्युत्तरपूर्वमंहः धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता येन समर्चिता त्वम् वासस्तदीयो मणिपादरक्षे लक्ष्म्यालकामप्यधरीकरोति धन्या मुकुन्दस्य पदानुषङ्गात्
धनीयता येन समर्चिता त्वम् वासस्तदीयो मणिपादरक्षे लक्ष्म्यालकामप्यधरीकरोति धन्या मुकुन्दस्य पदानुषङ्गात् धनीयता येन समर्चिता त्वम् वासस्तदीयो मणिपादरक्षे लक्ष्म्यालकामप्यधरीकरोति पदेन विष्णोः किमुते तरेषाम् विसृज्य सङ्गम् समुपासते त्वाम् करोषितान् किम् त्वमपेतकामान् कालेन पादावनिसत्यकामान् पदेन विष्णोः किमुते तरेषाम् विसृज्य सङ्गम् समुपासते त्वाम् करोषितान् किम् त्वमपेतकामान् कालेन पादावनिसत्यकामान् पदेन विष्णोः किमुते तरेषाम् विसृज्य सङ्गम् समुपासते त्वाम् करोषितान् किम् त्वमपेतकामान् कालेन पादावनिसत्यकामान् अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप्तपदम् प्रभावात् अन्वेषयन्त्यागमिकम् निधानम् अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप्तपदम् प्रभावात् अन्वेषयन्त्यागमिकम् निधानम् अभ्यासयोगेन निगृह्यमाणैः अन्तर्मुखैरात्मविदो मनोभिः मातस्त्वया गुप्तपदम् प्रभावात् अन्वेषयन्त्यागमिकम् निधानम् मूर्धना दधानाम् मणिपादुके त्वाम् उत्तंसितम् वा पुरुषम् भवत्या वदन्ति केचित् वयमामनामः त्वामेव साक्षादधिदैवतम् नः मूर्धना दधानाम् मणिपादुके त्वाम् उत्तंसितम् वा पुरुषम् भवत्या वदन्ति केचित् वयमामनामः त्वामेव साक्षादधिदैवतम् नः मूर्धना दधानाम् मणिपादुके त्वाम् उत्तंसितम् वा पुरुषम् भवत्या वदन्ति केचित् वयमामनामः त्वामेव साक्षादधिदैवतम् नः मूर्धना सतामधस्तात् उपरि च विष्णोः पदेन सङ्घटिता अदवीयसीम् विमुक्तेः पदवीमवयन्ति पादुके भवति मूर्धना सतामधस्तात् उपरि च विष्णोः पदेन सङ्घटिता अदवीयसीम् विमुक्तेः पदवीमवयन्ति पादुके भवति मूर्धना सतामधस्तात् उपरि च विष्णोः पदेन सङ्घटिता अदवीयसीम् विमुक्तेः पदवीमवयन्ति पादुके भवति इति श्रीपादुकासहस्रे प्रभावपद्धतिः तृतीया कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।